मित्राणि नमस्ते मित्राणि संभाषणकृतं वार्तावाहिनी अत्र वेदसिन्धु महोदयस्य गृहं वयम् अत्र आगतवन्तः। किमर्थम् इत्युक्ते अत्र वेदसिन्धु महोदयस्य पुत्रः इदानीं वेदं पठति, अपि च संस्कृतेन अवलीलया सम्भाषणं कुर्वन् अस्ति। एकः संस्कृतभाषा आचार्यः संस्कृतभाषा विकासार्थं वेदानां विकासार्थं तस्य एकैकं पुत्रं तत्र गुरुकुलं संप्रेष्य गुरुकुलं प्रेषयित्वा इदानीं सः किं वदामः वेद अध्ययनार्थं वेदैः सह आधुनिकविद्याः अपि सः एषः बालकः सम्यक् पठति। एतस्य बालकस्य नाम अस्ति वेदार्थः। एवमेव एतस्य पितामहः अत्र अस्ति, वेदधर्ममुनिः वर्तते। एते सर्वेपि वेदांगानां सर्वेषामपि विकासाय, सर्वतोमुख विकासाय, सर्वांगीण विकासाय, गृहं गृहं प्रति, समाजं प्रति, व्यक्तिं प्रति तत्र संभाषणं गच्छतु इति निनादेन इदानीम् एते बहु श्रममानाः वर्तन्ते, श्रमं कुर्वन्ति। अयं बालकः वेदार्थः इदानीं संस्कृतेन यदा तदा इति अत्र 10 वाक्यानि वर्तन्ते। एतानि दिव्यानि नित्यदैनन्दिन व्यावहारिक सम्भाषणवाक्यानि पठित्वा श्रावयति। वयं सावधानचित्तेन एतानि वाक्यानि वेदार्थः एतानि सर्वाणि वाक्यानि उच्चैः भवान् पठतु, कण्ठं किञ्चित् उच्चतरं करोतु। धन्यवादः। आरम्भं करोतु। यदा तदा एते द्वे पदे उपयुज्य संस्कृतेन सुन्दराणि नित्य दैनन्दिन व्यावहारिक वाक्यानि रचयेम। यदा गुरुः आह्वयति तदा शिष्यः तस्य समीपं गच्छति। यदा अध्यापकः आगच्छति तदा छात्राः उत्तिष्ठन्ति। यदा एकादशी अस्ति तदा अहम् उपवासं करोमि। यदा विशेषदिनम् अस्ति तदा अहं मन्दिरं गच्छामि। यदा मम जन्मदिनम् अस्ति तदा मम माता पायसं करोति। यदा आचार्यः पृच्छति तदा छात्रः उत्थाय उत्तरं ददाति। यदा सूर्योदयः भवति तदा कमलं विकसति। यदा सीटीकारवः भवति तदा वर्गस्य आरम्भः भवति। यदा परीक्षा भवति तदा बालकः पठति। यदा ध्यानं करोति तदा अहं पद्मासने उपविशामि। मित्राणि पश्यतु, अयं बालकः लीलया संस्कृतं पठति। इत्युक्ते तात्पर्यं किम् इत्युक्ते संस्कृतभाषा कठिना भाषा नास्ति। बालकः अपि संस्कृतभाषया लीलया वाक्यानि श्रोतुं, वक्तुं, पठितुं, लेखितुं च शक्नोति इति वेदसिन्धु महोदयस्य पुत्रः एवं निरूपितवान् अस्ति। अहं प्रभुत्वजनान् निवेदयामि यत् LKG तः KG तः PG पर्यन्तं संभाषणकृतं पाठान्, वेदपाठान्, पौरोहित्यपाठान् योजयन्तु। वयं विश्वमानवेभ्यः, विश्वबालान्, तरुणान्, प्रौढजनान् च संभाषणकृतं वेदं, पौरोहित्यं च पाठयित्वा पुनः अखण्ड संस्कृत संभाषण भारतस्य, संभाष विश्वस्य निर्माणं कुर्याम इति अस्माकं SSP संस्कृतं न्यूस् चैनल् बहु श्रममाना अपि अस्ति। वयं सर्वे मिलित्वा पुनः संभाषणकृतं गृहं गृहं प्रति आनयेम। ग्रामं गच्छेम, संस्कृतशिक्षां यच्छेम, सर्वेषामपि तृप्तिहितार्थं स्वक्लेशं नहि गणयेम इति निनादेन वयं संभाषणकृतं गृहं गृहं प्रति नयेम इति उक्त्वा अहं वाणीतः विरामं स्वीकरोमि। डॉक्टर राजेन्द्र प्रसादः, संस्कृतभाषा रिपोर्टर्, अनन्तरं लेक्चरर् च। इदानीं विरामदिनेषु अत्र आगतवान् अस्ति। अयं महोदयः बालकः इदानीं प्रातः आरभ्य सायङ्कालपर्यन्तं तत्र गुरुकुले कीदृशी दिनचर्या भवति, तत्र कीदृशरूपेण कक्ष्याः भवन्ति, कालयापनादिकं, पठनादिकं, वेदाध्ययनादिकं कथं भवति इदानीं सम्यक्तया व्याख्याति, विवृणोति। वयं संस्कृतेन विवृणोति। वयं सावधानचित्तेन शृणुमः। वदतु बालक। वयं प्रातःकाले 4 वादने उत्तिष्ठामः। तदनन्तरं वयं सपाद 4 वादने वयं मन्त्रपाठं कुर्मः। तदनन्तरं वयं जलं पीत्वा व्यायामं कुर्मः। सपाद 6 वादने वयं स्नानं कृत्वा यज्ञशालाम् उपस्थिताः। तदनन्तरं 7 वादने वयं यज्ञं कुर्मः। तदनन्तरं 8 वादनतः 8:30 पर्यन्तं वयं अल्पाहारं कुर्मः। तदनन्तरं वयं
सार्ध 9:15 वयं स्वाध्यायं कुर्मः। तदनन्तरं 9:00 वयं 10:00 12:00 वयं कक्षां भवति। तदनन्तरं 12:00 12:30 भोजनं कुर्मः। तदनन्तरं 2:15 वयं विश्रामं कुर्मः। तदनन्तरं 2:00 वयं कक्षां भवति। तदनन्तरं 4:00 5:30 वयं क्रीडामः। तदनन्तरं 5:30 वयं स्नानं कृत्वा शालायाम् उपस्थिताः। तदनन्तरं 6:00 वयं स्वाध्यायं कृत्वा यज्ञं कुर्मः। 7:30 वयं भोजनं कृत्वा 7:30 8:30 स्वाध्यायं कृत्वा जलं दुग्धं पीत्वा वयं शयनं कुर्मः। महानानन्दः। पश्यतु गुरुकुले कीदृशी तत्र दिनचर्या भवति इति सम्यक्तया संस्कृतेन वर्णितवान् आसीत्। मित्राणि, अयं बालकः संस्कृतेन गणितशास्त्रं रसायनशास्त्रं सर्वाणि शास्त्राणि संस्कृतभाषामाध्यमेन पठन् अस्ति। अतः पूर्वं कृतयुगे त्रेतायुगे द्वापरयुगे च श्रीकृष्णस्य मातृभाषा माध्यमभाषा अपि संस्कृतम् आसीत्। रामः संस्कृतभाषा माध्यमेन एव सर्वाणि शास्त्राणि काव्यानि अधीत्य विश्वं जितवान्। इदानीं भावनिकाले अयं पुत्रः अपि वैरसिन्धुमहोदयस्य पुत्रः अपि रामः इव स्वामी दयानन्द सरस्वती इव एवमेव श्रीकृष्णः इव संस्कृतेन भाषित्वा पुनः निश्चयेन विश्वविजेता भवतु इति वयं सर्वे आशास्महे इति उक्त्वा अहं वाणीतः विरामं स्वीकरोमि। संभाषणकृतं वार्तावाणी संस्कृतं रिपोर्टर् डॉक्टर राजेन्द्र प्रसादः। धन्यवादः।